మాతంగిదేవి దశ మహావిద్యలలో తొమ్మిదవ మహావిద్య మాతంగి కళ సంగీతం మరియు అభ్యాసానికి దేవత అయిన సరస్వతీదేవి యొక్క తాంత్రిక రూపంగా చెప్పబడింది అందుకే మాతంగిదేవిని తాంత్రిక సరస్వతి అని కూడా అంటారు ఆమె ప్రసంగం జ్ఞానం సంగీతం మరియు కళలను నియంత్రిస్తుంది శ్రీ మాతంగి అష్టోత్తర శతనామావళి ఆ తల్లి యొక్క నూట ఎనిమిది దివ్యనామాలను సూచిస్తుంది శ్రీ మాతంగి అష్టోత్తర శతనామవళి జీవితంలో ఉన్న అన్ని కోరికలను ఆకాంక్షలను నెరవేరుస్తుంది ఎవరైతే శ్రీ మాతంగి అష్టోత్తర శతనామవళిని భక్తితో జపిస్తారో లేదా వింటారో ఆ దేవత సంతోషించి భక్తునిపై తన అనుగ్రహాన్ని మరియు ఆశీర్వాదాలను ఖచ్చితంగా కురిపిస్తుంది శ్రీ మాతంగి అష్టోత్తర శతనామవలి ॐ सिद्धरूपाय नमः ॐ योगिन्यै नमः ॐ भद्रकाल्ये नमः ॐ रमाय नमः ॐ भवान्यै नमः ॐ भवप्रीतिदाय नमः ॐ भूतियुक्ताय नमः ॐ भवाराधिताय नमः ॐ भूतिसंहत्कराय नमः ॐ त्रे नमः ॐ दनागारदृष्ट्यै नमः ॐ दने ॐ दनेशाच्चिताय नमः ॐ धीरवाक्यवाराङ्ग्ये नमः ॐ प्रकृष्टप्रभारूपिण्यै नमः ॐ कामरूपप्रहृष्टाय नमः ॐ महाकीर्तिदाय नमः ॐ कर्णामाञ्जल्ये नमः ॐ कराळि भगायै घोररूपायै नमः ॐ भगाङ्गे नमः ॐ बगाहाय नमः ॐ भगप्रीतिराय नमः ॐ भीमरूपाय नमः ॐ भवान्यै नमः ॐ महाकौसिक्ये नमः ॐ कूस ॐ कोषपूर्णाय नमः ॐ किशोरी किशोरीकिशोरप्रियाणाय नमः ॐ महाकारण कारणायै नमः ॐ कर्मशीलाय नमः ॐ कपालिप्रसिद्धाय नमः ॐ महासिद्धखण्डाय नमः ॐ मकारप्रियायै नमः ॐ मानवरूपायै नमः ॐ महेश्याय नमः ॐ महोल्लासिनीलास्यलीलायज्ञै नमः ॐ क्षमाक्षेमशीलायै नमः ॐ क्षपाकारिण्यै नमः ॐ अक्षयप्रीताय नमः ॐ भूतियुक्ताय नमः ॐ भवान्यै नमः ॐ भवाराधिताय नमः ॐ भूतिसत्यात्मिकाय नमः ॐ प्रभोद्भासिताय नमः ॐ भानुभास्वत्काराय नमः ॐ धरादीशमात्रे नमः ॐ धरागारदृष्ट्यै नमः ॐ दरेशार्चिताय नमः ॐ धीवरादीवराज्यै नमः ॐ प्रकृष्टप्रभारोपान्यै नमः ॐ कृतस्वरूपायै नमः ॐ स्वरूपप्रियाय नमः ॐ चलत् चलत्काल्कामिन्ये नमः ॐ काम्पयुक्ताय नमः ॐ कपालाचालाय नमः ॐ कालकोद्धारिन्ये नमः ॐ कदम्बप्रियाय नमः ॐ कोटरीकोटदेहाय नमः ॐ क्षमाय नमः ॐ कीर्तिदाय नमः ॐ कर्णरूपाय नमः ॐ काष्मे नमः ॐ क्षमग्ने नमः ॐ क्षयप्रेमरूपाय नमः ॐ क्षपाय नमः ॐ शयाक्षाय नमः ॐ श नमः ॐ शयप्रान्तराय नमः ॐ शवत्कामिन्ये नमः ॐ क्षारिणी क्षीरपूर्णाय नमः ॐ शिवाङ्गे नमः ॐ शाकम्भर्ये नमः ॐ महासाकयज्ञाय नमः ॐ ॐलप्रशाकाय नमः ॐ शकाह्वाय नमः ॐ शकाह्वासाकय्ये नमः ओं शाए नमः ओं सकाक्षात्रोषा नमः ओं सुषा नमः ओं सुरेखाए नम ओं हाशेषयेपवीत प्रियाय नम ओं जयंते नमः ओम जयाय जागृति योग्य रूपाये नमः ओम जयंगाये नमः ॐ जपध्यानसन्तुष्टसंज्ञाय नमः ॐ जयप्राणरूपाय नमः ॐ जयस्वर्णदाय नमः ॐ जयज्वालिनीयामिन्ये नमः ॐ याम्यरूपाय नमः ॐ जगन्मातृरूपाय नमः ॐ जगद्रक्षणाय नमः ॐ स्वदा नमः ॐ विलम्बा विलम्बाय नमः ॐ षडङ्गाय नमः ॐ महालम्बरूपासिहस्ताय नमः ॐ पदहारिणीहार्यान्ये नमः ॐ हारिण्ये नमः ॐ महामञ्जलाय नमः ॐ मङ्गलप्रेमकीर्त्येन्ये नमः ॐ निशिम्बाच्छिदाय नमः ॐ सुम्मदर्पत्वाहाय नमः ॐ आनन्दबीजादिमुक्तस्वरूपाय नमः ॐ चण्डमुण्डा पदमुख्यचण्डाय नमः ॐ प्रचण्डा प्रचण्डप्रचण्डाय नमः ॐ महाचण्डवेगाय नमः ॐ चलच्छामराय नमः ॐ चामरान्तकीर्तये नमः ॐ शुचामीकरचित्रभूषणद्वलाङ्ग्यै नमः ॐ सुसङ्गीतगीताय नमः इति श्रीमातङ्गश्चोत्तरशतानामवलिः सम्पूर्णः